ॐ नारद उवाच प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं स्मरे नित्यं मायुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं तुम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद्गणपतिस्तोत्रं षड्भिरमहर्षेः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टेभ्यो ब्राह्मणेभ्यश्च लिखितवायः समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः श्रीनारदपुराणे सङ्कटनासनं नाम गणेशस्तोत्रं सम्पूर्णम्